सिंहकारक ब्राह्मणकथा। कस्मिंश्चित् ग्रामे 4 ब्राह्मणपुत्राः निवसन्ति स्म। ते मित्राणि आसन्। सर्वे अपि ते दरिद्राः। एकदा ते अचिन्तयन्, अहो, अतिदरिद्रं खलु अस्माकं जीवनं। कथमपि तत् ऐश्वर्यसम्पन्नं करणीयम् एव। एवं विचिन्त्य ते देशान्तरं गत्वा धनार्जनं कर्तुम् उद्युक्ताः। तेषु 3 ब्राह्मणपुत्राः विद्यायुक्ताः आसन्। तैः सर्वाणि शास्त्राणि अधीतानि। किन्तु यद्यपि ते शास्त्रपारङ्गताः, तथापि ते चतुराः न आसन्। चातुर्यं तु अधीतशास्त्रस्य उचितप्रयोगे भवति। तत्र तु तेषां सामर्थ्यं स्वल्पमेव। किन्तु चतुर्थः ब्राह्मणपुत्रः खलु चतुरः। सः प्रज्ञायुक्तः, परं न विद्याशिक्षितः। तेन शास्त्राध्ययनं न कृतम्। अतः अन्ये 3 ब्राह्मणाः सर्वदा तम् उपहसन्ति स्म। ते सर्वे तेषाटनम् आरब्धवन्तः। मार्गे एकं गहनम् अरण्यमासीत्। तत्र तैः ब्राह्मणपुत्रैः कानिचित् अस्थीनि दृष्टानि। समीपं गत्वा तैः अवगतम्, एतानि मृतसिंहस्य अस्थीनि सन्ति। तद् दृष्ट्वा प्रथमः ब्राह्मणपुत्रः अवदत्, भोः मित्राणि, अयमेव कालः शास्त्रपरीक्षणस्य। मम शास्त्रसामर्थ्यात् अहम् अस्य सिंहस्य शरीरं निर्मातुं शक्तः। तदा द्वितीयः अवदत्, अयि भोः, एतत्तु बहु सुकरम्। अहं तावत् अस्य शरीरं रक्तमांसेन पूरयितुं शक्नोमि। तृतीयः ब्राह्मणपुत्रः अभणत्, मित्राणि, मम विद्या तु सर्वश्रेष्ठा अस्ति। अहमपि शरीरं मांसं च निर्मातुं शक्नोमि। परं न केवलं तत्, अहं तु सिंहं जीवयितुमपि शक्नोमि। एतत् श्रुत्वा सर्वे आश्चर्यचकिताः। स्वपाण्डित्यं दर्शयितुं ते उत्सुकाः। चतुर्थः ब्राह्मणः सर्वम् अपश्यत्। सर्वं श्रुत्वा सः अवदत्, अयि मित्राणि, न मम त्वत्सदृशं पाण्डित्यम्। किन्तु मृतसिंहस्य पुनरुज्जीवनं न उचितं भाति। तदा तस्य मित्राणि तम् उपाहसन्, अवदन् च, मित्र, सम्यक् वदसि। न त्वयि अस्मत्सदृशं विद्यासामर्थ्यं। किन्तु वयं विद्यावन्तः योग्यायोग्यम् अवगच्छामः। अतः त्वं तूष्णीं तिष्ठ। एवमुक्त्वा ते स्वविद्यां प्रदर्शयितुम् आरब्धवन्तः। चतुर्थः ब्राह्मणः मनसि अचिन्तयत्, न मयि ईदृशं विद्यासामर्थ्यम्। किन्तु मम प्राणाः मम प्रियाः। एवं विचिन्त्य सः वृक्षम् आरोहत्। ततः एव सर्वम् अपश्यत्। प्रथमः ब्राह्मणः सिंहस्य शरीरं निर्मितवान्। द्वितीयः तस्मिन् मांसं रुधिरं च अयोजयत्। अपि च तृतीयेण तच्छरीरं प्राणयुक्तं कृतम्। स्वपाण्डित्येन ते ब्राह्मणपुत्राः नितरां हृष्टाः, गर्विताः च। किन्तु अहो बत, जीवितः सः सिंहः उच्चैः गर्जनां कृतवान्। अपि च तान् ब्राह्मणपुत्रान् प्रहत्य अभक्षयत्। यदा सिंहः ततः निरगच्छत्, तदा चतुरः सः चतुर्थः ब्राह्मणपुत्रः वृक्षात् अवतीर्य गृहं गतः। अतः एव उच्यते, केवलं शास्त्रज्ञानं न पर्याप्तं, बुद्धिः अपि आवश्यकी।